ఓం శ్రీ పరమాత్మనే నమః. అథ శ్రీమద్భగవద్గీత అథ దశమోऽధ్యాయః విభూతియోగః. శ్రీభగవానువాచ భూయ ఏవ మహాభాగో శృణు మే పరమౌవచః. యతత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా न मे विदुःसुरगणाः प्रभवन्नमकर्षयः. अगमातिर्हि देवानां मकर्षीणां च सर्वशः. यो मामजमनातिं च वेत्ति लोकमहेश्वरम्. असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते. बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं तमश्शमः. सुखं दुःखं भवो भावः भयं चाभयमेव च. अहिंसा समता तुष्टिः तपोदानै यशो यशः. भवन्ति भावभूतानां मत्त एव पृथग्विताः. मकर्षयः शब्दपूर्वे चत्वारो मनवस्तथा मद्भावो मनसा जाताः. येषाल्लोके इमाः प्रजाः एता विभूतियोगञ्च मायो वेत्ति तत्त्वतः. सोऽविकम्पेन योगेन युज्येतनात् संशयः. अहं सर्वस्य प्रभावक मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः. मच्चित्ता मत्कथप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं तथामि बुद्धियोगन्तं येन मामुपयान्ति ते. तेषामेवानुकम्पार्थम् अगमज्ञानजन्तमक नाशयाम्यात्मा भावस्तक ज्ञानदीपेन भास्वता. अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् अतिदेवमजं विभुम्. आकुस्वामृष्य सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रवीक्षिमे. सर्वमेतत्कृतं मन्ये यन्मावतसि केशव. न हि ते भगवान् व्यक्तिं विदुर्देवानदानवाः. स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम. भूतभावन भूतेश देवदेव जगत्पते. वक्तुं वक्तुमर्हस्य शेषेण दिव्यं ह्यात्मविभूतयः. विभूतिभिर्लोकान् इमां स्तवं व्याप्य तिष्ठसि. कथो विद्याहमव्योगिन् त्वां सदा परिचिन्तयन्. केषु केषु च भावेषु सिद्ध्योऽसि भगवन्मया. विस्तरेणात्मनो योगं विभूतिं च जनार्दन. भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्. श्रीभगवानुवाच हन्त के कथयिष्यामि दिव्यह्यात्मविभूतयः. पराधन्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे.
अघमात्मा घुढाकेश सर्वभूताशयस्थितः अघमादिश्च मद्यं च भूतनामन्त एव च आदित्यानाममहो विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसुर् भगवच्चास्मि मेरुशिखरिनामकं पुरोदसाञ्च मुख्यं च विद्धेत्पार्थ बृहस्पतिं सेनानीनामहं स्कन्दक सरसामस्मि साकरक महर्षीणां भृगुरकं गिरामस्मैकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां वित्तिमामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानां महोवज्रं धेनूनामस्मि कामधुक् प्रजानश्चास्मि कन्दर्प सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वृणोयदसामकं पितॄणां मध्यमा चास्मि यस्यमदामहं प्रह्लादश्चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां भवनः भवतामस्मि रामशस्त्रकृतामकं चषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवीं सर्गाणामतिरन्तश्च मद्यं चैवागमर्जुन अध्यात्मविद्या विद्यानां वाताः प्रवर्ततामहम् अक्षराणां मकारोऽस्मि द्वन्द्वः समासिकस्य च अहमेवक्षयः कालः तथाहौ विश्वतो मुखं मृत्युः सर्वहरच्चागम् उद्भावश्च भविष्यतां कीर्तिश्रीर्वाक् च नारीणां स्मृतिर्मेधा धृतिः क्षमाम् प्रकत्साम तथा साम्नां गायत्री छन्दसामकं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामकं जयोऽस्मि यवसो योऽस्मि सत्त्वं सत्त्ववतामकं वृषीणा वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहौ व्यासः कवीनां मुषणा कविः दण्डोतमयतामस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि कुह्यानां ज्ञानं ज्ञानवतामकं यच्चापि सर्वभूतानां बीजं ततहमर्जुन न ततस्ति विना यत् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष धुत्तेषतः प्रोक्तः विभूतेर्विस्तरो मया यत् विभूतिमत्सत्त्वं
श्रीमधुर्जितमेव वां तद्देवा कच्छत्वं मम तेजोंश सम्भवम् अथवा बहुनैतेन किञ्ज्ञातेन तवार्जुन विष्टभ्यहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः। विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमात्मा संज्ञितं यत्त्वयुक्तौ वचस्तेन मोहोऽयौ विगतो मम भवाप्यौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे भारतरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यतीत्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून् यदृष्टपूर्वाणि पश्चाच्चर्याणि भारत एकैकस्तञ्चकृत्स्नं पश्याद्यत् सचराचरम् मम देहे कुटाकेशे यच्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिं दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यकान्तानुलेपनम् सर्वश्चर्यमयं देवम् अनन्तौ विश्वतो मुखम् दिवि सूर्यसहस्रस्य भवत्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थञ्जगत्कृत्स्नं प्रविभक्तमनेकथा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततस्तविस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिर्भाषत अर्जुन उवाच पश्यामि देवं स्तव देवदेके सर्वांस्तथा भूतविशेषसङ्कान् ब्रह्माणमीशं कमलासनस्थं ऋषींश सर्वाणुरकांश दिव्याम् अनेकबाहूतरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप क्रीडिनं कदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षयं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम्
त्वमक्षर परमो वेदितव्यं त्वमस्य विश्वस्य परन्निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तभागुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुतावक्त्रं स्वतेजसा विश्वमिदन्तपन्तम् त्वया व्यापृतियोरितमन्तरं हि व्याप्यन् त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रन्तवेतं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचित् भीताः प्राज्वलयो गृह्णन्ति स्वस्तित्युक्त्वा मकर्षिसिद्धसङ्काः त्वन्ति त्वं श्रुतिभिः पुष्कलाभिः रुद्रादित्यवसवो ये च सान्त्याः विश्वेश्विनो मरुतशोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्काः विक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं मगते बहुवक्त्रनेत्रं महाबाहो बहुरूपातं बहुतरं बहुतं श्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं नभस्पृशन् दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु तं शाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निपानि दिशो न जाने न लभे च शर्म प्रसीद देवेश च कण्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सखैवावनिपालसङ्घैः भीष्मद्रोणस्तूतपुत्रोस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमणा विशन्ति तं श्राकरालानि भयानकानि केचित् विलग्नादशनान्तरेषु सन्तृष्यन्ते सूर्णितैरुत्तमाङ्गैः यथा नदीनां बहुवेकाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराका विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पदाङ्काः विशन्ति नाशाय संवृत्तवेकाः तथैव नाशाय विशन्ति लोकाः तवाभिवक्त्राणि संवृत्तवेकाः लेलिह्यत्सेक्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भालस्तवोग्राः प्रदपन्ति विष्णु आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देव वरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिकप्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निकथाः पूर्वमेव निमित्तमात्रं भवस्व साचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्तवं जहिमा व्यतिष्ठाका युध्यस्व चेतासि रणे सपत्नात् सञ्जय उवाच
एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाककृष्णं जगत्कथं भीतः प्रणम्य अर्जुन उवाच स्थाने हृषिकेशे तपःप्रकृत्या जगत्प्रकृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्काः कस्माच्च तेनानमरे नमेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश च कण्णिवास त्वमक्षरसदसत्तत्परयत् त्वमादित्यदेवः पुरुषः पुराणक त्वमस्य विश्वस्य परन्निधानम् तेऽसि वेद्यं च परं च ताम त्वया ततो विश्वमनन्तरूप वायुर्यमुग्निर्वरुणः शशाङ्कक प्रजापतिस्त्वां प्रपितामहश्च नमो नमस्तेऽस्तु सकश्च कृत्रवक पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामिदविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वग सखेति मत्वा प्रसभय्यदुक्तं हे कृष्ण हे माधव हे सखेति अजानता महिमानं तवेदं मया प्रमदात् प्रणये वापि यच्चावहासात्तम सत्कृतोऽसि विकारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं मये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य भूजस्य गुरुर्गरीयान् न त्वत्समोऽस्त्यप्यप्तिः कुतोऽन्यक लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यम् भिदेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं वृषितोऽस्मि दृष्ट्वा भयेन न च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश च कण्णिवास किरीटिनं कदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमखण्डतैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेतं रूपं परं दर्शितमात्मयोगात् तेजोमयो विश्वमनन्दमाद्यं यतन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञात्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुक्रैः एवं रूपश्चक्याकण्डलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावाः दृष्ट्वा रूपं घोरमीदृङ्ममेतं व्यपेतभिः प्रीतमानः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यार्जुनो वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयमास भूयक आश्वासयामास च पीतमेनं भूत्वा पुनः सौम्य वपुर्मकात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तक सचेतः प्रकृतिं कदक श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं
दृष्ट्वानसि यन्मम देव अभ्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणक नाको वेद नैन तपसा न दानेन न चेज्यया शक्य एवोवितो द्रष्टुं दृष्ट्वानसि मायतां भक्त्या त्वदन्यशक्यक अगमेवाविदोऽर्जुन जातुं द्रष्टुं च तत्त्वेन प्रष्टुं च परन्तप मत्कर्म कृतन्मत्परमग मद्भक्तः सङ्गवर्जितक निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाः योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनो योगो नाम एकादशोऽध्यायः। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाक। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र कमचित्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यवेशितचेतसां मय्येव मना आतस्त्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेभ्यसमर्थोऽसि मत्कर्म परमो भव मत्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिताः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् वशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैथः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखाः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पिता मनोबुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोद्विजते लोकाः लोकान्नोद्विजते च यः हर्षमर्ष भयोद्वेगैः मुक्तो यस्य च मे प्रियः अनपेक्षशुचिर्तक्षक उदासीनो कथव्यतक सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् यः स मे प्रियः शमः शत्रौ च मित्रे च तदा मानपमानयोगो शीतोष्णसुखदुःखेषु
समसङ्कविपर्जितक तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरक ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाधाना मत्परामाः भक्तास्ते तेतीव मे प्रियक ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।